मान्याः सुधीयाः मित्राणि सर्वेभ्यो नमो नमः। अद्य पुनः एकवारं वयम् अनेकेषां दिनानां व्यवधानानन्तरम् उपस्थिताः स्मः। विगते अष्टादशे पाठे यासुट् परस्मैपदेषु धात्वो निच इति सूत्रस्थाः पंक्तयः नित्योक्तेर्ज्ञायते क्वचिदनुबन्धकार्येऽपि अनल्विधौ इति प्रतिषेधः इति। श्नादेशस्य शानचः षित्वम् अपि इह लिङ्गम्। एताः पंक्तयः व्याख्याताः अनतिविस्तरेण। आशास्महे भवद्भिः सर्वैरपि व्याख्यानं श्रुतम् अंगीकृतं च स्यात्। यदि तत्र कापि अस्पष्टता स्यात् तदा यूट्यूब माध्यमेन वयं सूचनीयाः। यदि केचन प्रश्नाः स्युः तर्हि स्वकीयाः प्रश्नाः अपि भवद्भिः उपस्थापनीयाः। अग्रिमेषु पाठेषु तेषां यथामति समाधानं वक्तुं प्रयतिष्यते। अद्य शुट्तिथोः इति सूत्रमारभ्य विधिलिङ्लकार प्रक्रियायाम् उपयुज्यमानानि यानि सूत्राणि तेषु सूत्रेषु याः व्याख्येयाः पंक्तयः सन्ति तासां पंक्तीनां व्याख्यानं संक्षेपेण इदानीम् आरभ्यते। तत्र प्रथमं शुट्तिथोः इति सूत्रे सूत्रवृत्त्यनन्तरं पंक्तिरियमस्ति सुटा यासुण् न बाध्यते। लिंगो यासुट् तकार थकारयोः सुट् इति विषय भेदात्। प्रश्नः उपतिष्ठते यत् यासुट् परस्मैपदेषु धात्वो ङिच्च इति सूत्रेण लिंगादेशानां परस्मैपदानां यासुडागमो विधीयते, किंच शुट्तिथोः इति सूत्रेण लिंगादेशानां अवयवाः ये तकार थकाराः तेषां सुट् आगमोऽपि विधीयते। अनयोः सुट् यासुटोः परस्परं बाध्य बाधक भावः किमर्थं न भवति। यासुट् विधायकं सूत्रं पूर्वं वर्तते तृतीयाध्याये चतुर्थ पादे त्र्यधिकम् 100तमम्। किंच शुट् विधायकं सूत्रं ततः परं वर्तते तत्रैव अध्याये तत्रैव पादे 7+100तमम्। अतः परेण सुटा पूर्वस्य यासुटः बाधः किमर्थं न भवति इति प्रश्नः मनसि उपस्थितो भवति। तस्य प्रश्नस्य समाधानम् अत्र ग्रन्थकृता विहितम्। यत् सुटा परेणापि सुट् विधायकेन सूत्रेण यासुट्
पूर्वमपि यासुद्विधायकं सूत्रम् अत्र बाध्यते न। अनयोः सुट यासुटोः मध्ये बाध्य बाधक भावो नास्ति, अपितु यासुडागमोऽपि भवति सुडागमोऽपि भवति यदि लिंगादेशे तकारः थकारो वा अस्ति तर्हि। किमर्थं न भवति बाध्य बाधक भावः तत्र कारणम् उच्यते विषय भेदात्। अस्ति अत्र विषय भेदः आगमी भेदः। यासुडागमः भवति लिंगादेशानां परस्मैपदानां प्रत्ययानां, सुडागमश्च भवति लिंगादेशावयवस्य तकारस्य थकारस्य च इति आगमी रूप विषय भेदोत्र वर्तते। अतः विषय भेदात् अनयोः विप्रतिषेधाभावात् बाध्य बाधक भावो नास्ति। विप्रतिषेध एव नास्ति। लिंगादेशानां भवतु यासिट् तदवयवयोः लिंगादेशावयवयोः तकार थकारयोः भवतु सुट् कोस्ति विरोधः। विरोधाभावात् विप्रतिषेधाभावात् अत्र बाध्य बाधक भावो नास्ति इति अस्याः पंक्तेः आशयः वर्तते। अवगतं भवद्भिः? अग्रे सलोप विधायकं सूत्रम् अस्ति। लिंगः सलोपो नन्तस्य अस्य सूत्रस्य वृत्ति प्रदर्शनानन्तरम् उक्तम् इति सकारद्वयस्यापि निवृत्तिः। यासुटः सकारस्य सुटः सकारस्य च उभयोरपि सकारयोः सकृत एव लिंगः सलोपो नन्त्यस्य इत्यनेन सूत्रेण लोपो भवति। स्पष्टमस्ति अत्र तु व्याख्येयं किमपि नास्ति। अग्रे अत्रैव पंक्तिरस्ति। सुटः श्रवणं तु आशीर्लिङ्गि स्फुटतरं तु तत्रापि आत्मने पदे। अत्र प्रश्नः उपस्थितो भवति। सुट् तिथोः इति सूत्रेण तकार थकारयोः सुडागमो विधीयते। तस्य च सकारस्य लिंगः सलोपो नन्त्यस्य इत्यनेन लोपो भवति। अन्त्य भिन्नस्य सकारस्य लोपः क्रियते। यथा यासुटः सकारस्य लोपः क्रियते तथैव सुटः अपि सकारस्य लोपः क्रियते। यासुटः सकारस्य लोपे कृते अपि आशीर्लिङ्गि भूयासुः इत्यादौ सकारस्य श्रवणं भवति। भूयात् भूयास्तां भूयासुः अत्र यासुटः सकारः श्रूयते। आर्धातुकलिङ्गि तु सकारलोपो नास्ति। सकारलोपः सार्वधातुकलिङ्गि एव अस्ति। अतः यासुटः सकारस्य तु चारितार्थ्यं जातम्, परन्तु सुटः सकारस्य श्रवणं तु भवेत् इत्यादिषु प्रयोगेषु कुत्रापि न दृश्यते। भवेत् भवेतां भवेयुः भवेः भवेतं भवेत भवेयं भवेव भवेम कुत्रापि प्रयोगे सुटः श्रवणं नास्ति। अतः शुड् विधानम् एव किमर्थम् इति प्रश्नः उपस्थितः। तस्य प्रश्नस्य उत्तरं दत्तं। सुटः श्रवणं तु आशीर्लिङ्गि। आशीर्लिङ्गि सुटः श्रवणं भवति
अतः शुड विधानम विधि लिंगी एव सुटः सकारस्य लोपो भवति आशीर लिंगी तु लोपो न भवति तस्य आर्धधातुकत्वात् सकार लोपः कुत्र भवति सार्वधातुक लकारे विधिलिंग लकारः सार्वधातुक संज्ञकः तत्र सकार लोपः अस्ति आशीर लिंग तु आर्धधातुक संज्ञकः लिंगाशीषि आशीषि लिंगस्तिंग आर्धधातुक संज्ञा स्यात् इति सूत्रार्थ तत्र सकार लोपो नास्ति तत्र सकारः श्रूयते अतः शुड विधानम तत्र आशीर लिंगी सार्थकम यथा भूयास्ताम तत्र सकारः श्रूयते भूयास्तम भूयास्त सकारः श्रूयते न वा तत्र या सुटः सकारः श्रूयते सुटः सकारो वा वक्तव्यं या सुडागमोपि भवति सुडागमोपि भवति तत्र यः सकारः श्रूयते सः सकारः या सुटः अस्ति सुटो वा अस्ति सुटः सकारः अस्ति या सुटः सकारः न श्रूयते कुतो न श्रूयते या सुटः सकारस्य संयोगादित्वात् लोपो भवति भू यास स ताम अस्याम अवस्थायां स इति सकारद्वय संयोगः तस्मात् संयोगात् परः झल् वर्तते तकारः तस्मिन् झलि परे संयोगादेः या सुटः सकारस्य लोपो भवति सुट सकारः अवशिष्यते तस्य तु लोपः न संभवति यद्यपि सकार तकार संयोगः अस्ति किन्तु तस्मात् संयोगात् परः झल् नास्ति स त आम् तकारात् परः आकारः वर्तते अतः सकार तकार संयोगस्य आदेः सकारस्य सुटः सकारस्य लोपो न संभवति तत्र श्रूयते सकारः अवगतम् भूयास्ताम् इत्यादौ आशीर्लिंगी सुटः सकारस्य स्पष्टं श्रवणं भवति सुटः श्रवणं तु आशीर्लिंगी स्फुटतरं तु तत्रापि आत्मनेपदे पुनः इयं पंक्तिः किमर्था यदि भूयास्ताम् इत्यत्र सुटः सकारस्य श्रवणं भवति तर्हि तेनैव उत्तरं प्रदत्तं पुनः अग्रे किमर्थम् उच्यते स्फुटतरं तु तत्रापि आत्मनेपदे अत्र शंकितुं शक्यते यत् भूयास्ताम् इत्यादि प्रयोगाः सुटि कृते अपि साधयितुं शक्यन्ते सुटि अकृते चापि साधयितुं शक्यन्ते यदि तत्र सुड न भवति तथापि श एव प्रयोगः साध्यते कथं भू धातोः आशीर्लिंगी लकारस्य स्थाने द्विवचने प्रथम पुरुष द्विवचने तामादेशे यासुडागमे भू यास तस तसः तामादेशे भूयास्ताम् अत्र सुठ मा भूत तर्हि किं रूपं सिद्धं जातं भूयास्ताम् सुटं विनापि भूयास्ताम् इति रूपं सिद्धं न वा सिद्धं भूयास्ताम् यदि सुट भवति तदापि भूयास स ताम् अत्र सकारद्वय संयोगस्य आदेः या सुटः सकारस्य लोपे भूयास्ताम् इत्येव सिद्ध्यति सुटि कृतेपि भूयास्ताम् सुटि अकृते अपि भूयास्ताम् यदि एकम एव रूपं साध्यते तदा
किमर्थं सुडागम विधिः इति प्रश्नः पुनरपि तथैव उपस्थितः। तत्र भूयास्ताम् इत्यादौ अनचि च इति सकारस्य द्वित्वे कृते द्विषकारकम् अपि रूपं साधयितुं शक्यते। सुडागमे क्रियमाणे अपि सुडागमे अक्रियमाणेपि द्विषकारकम् अपि रूपं साधयितुं शक्यते। द्वित्वस्य वैकल्पिकत्वात् द्वित्वपक्षे द्विसकारकं रूपं कथं सुट् क्रियतां सुटि कृते भूयास् स ताम् इति रूपम् अस्ति। अत्र संयोगादेः सकारस्य लोपो भवति। पुनः सुटः सकारस्य द्वित्वं क्रियताम् अनचि च इति अचः परस्यैरो द्वे भवति। अच वर्तते आकारः तस्मात् परः यर् सकारः तस्य द्वित्वे कृते किं रूपं जातं भू यास स ताम सकारद्वय विशिष्टं रूपं कदा जातं सुटि कृते तथैव सुटि अकृते अपि भू यास ताम इत्यत्र सकारस्य द्वित्वे भूयास सताम इति रूपं जातं। एक सकारकं रूपम् अपि द्विसकारकं रूपम् अपि यदा सुटि कृतेपि साधयितुं शक्यते सुटि अकृतेपि साधयितुं शक्यते तदा सुडागम विधानं तु निष्प्रयोजनं दृश्यते। किमर्थः सुडागम विधिः इति प्रश्नः तदवस्था एव संजातः। अतः उत्तरं दत्तं स्फुटतरं तु तत्रापि आशीर्लिंगी अपि आत्मनेपदे तत्र शुटं विना सकारस्य श्रवणं भवितुं नार्हति। एधिशिष्ट आत्मनेपदी धातुः एध धातुः तस्य आशीर्लिंगी प्रथम पुरुषैक वचने तादेशे स्युडागमे तकारस्य सुडागमे आर्धातुकस्य बलादेः इति सी स त इत्यस्य इडागमे एद ई सी स त सकारद्वयस्य अपि षत्वे आदेश प्रत्यययोः इति षत्वे तकारस्य षकारयोगे ष्टुत्वे किं रूपं सिद्ध्यति एधिशिष्ट। अत्र यदि सुट न स्यात् तर्हि किम् इदं रूपं सिद्ध्येत नहीं साधयितुं शक्येत। अत्र सुटि कृते एव तकार पूर्ववर्ती षकारः श्रोतुं शक्यते सुटि अकृते नैव श्रोतुं शक्यते। अतः तत्रापि आशीर्लिंगे अपि आत्मनेपदे एधिशिष्ट इत्यादिषु प्रयोगेषु स्फुटतरं सकारस्य श्रवणं भवति। अतः सुडागम विधिः व्यर्थो नास्ति। एवं लिंगः सलोपो नन्त्यस्य इति सूत्रस्थाः पंक्तयः अपि व्याख्याताः। अग्रे सूत्रार्थास्तु पूर्वम् एव उक्ताः सन्ति अतः पौनरुक्त्य दोष भयात् पुनः न उच्यन्ते। केवलं व्याख्येयाः याः पंक्तयः सन्ति ताः एव व्याख्यायन्ते। अतो येयः इति यादेश विधायकं सूत्रम् अस्ति। अतः परस्य सार्वधातुकावयवस्य या इत्यस्य इय स्यात् इयं वृत्तिरस्ति। अतः ह्रस्वात् अकारात् परः यः सार्वधातुकावयवः या इति सार्वधातुक लकारः विधिलिंग लकारः तस्य अवयवः यः यासुटः या इति शब्दः सकार लोपे कृते या इति अवशिष्यते। तस्य या इत्यस्य स्थाने
इ आदेशो भवति अनेन सूत्रेण अर्थः पूर्वं विवृतः एव। इदानीं पंक्तिरस्ति सार्वधातुके किं चिकीर्ष्यात् शंका समाधाने स्तः। अतो येयः इति सूत्रस्य वृत्तौ उक्तं सार्वधातुकावयवस्य या इत्यस्य, या इत्यस्य विशेषणं वर्तते सार्वधातुकावयवः। सार्वधातुके इति पदम् अनुवृत्तं, कुतः अनुवृत्तं? अस्मिन् अतो येयः इति सूत्रे सार्वधातुके इति पदम् अनुवृत्तं, रुदादिभ्यः सार्वधातुके इति सूत्रात्। तत्र यद्यपि सार्वधातुके इति सप्तम्यन्तं वर्तते, अत्र विभक्ति विपरिणामो विधेयः षष्ठ्यन्ततया। अत्र सार्वधातुकस्य इति भवति, तत्र या षष्ठी सा अवयवावयविभाव संबंधे षष्ठी ज्ञेया। अवयवः या अवयवी सार्वधातुक संज्ञकः लिंगादेशः, तयोः मध्ये संबंधः अवयवावयविभाव संबंधः। तो सार्वधातुक संज्ञकः यह लिंगादेशः, तदवयवः यह या इति शब्दः, तस्य या इत्यस्य स्थाने इ आदेशो भवति। अयम् अर्थः कृतः अस्ति।